एवं एवं नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः सभाय नमः। स्वतंत्रतायाः अमृत महोत्सवः सम्प्रति भारते महता वैभवेन परिपाल्यते। अस्माकं केंद्रीय संस्कृत विश्वविद्यालये अपि माननीयानां सुरभारती समुपासकानां कुलपतिवर्याणाम् आचार्य श्रीनिवास वर्खेडी महोदयानां मार्गदर्शने स्वातन्त्र्यस्य अमृत महोत्सवान्तर्गतं नानाविध शैक्षिक कार्यक्रमाणाम् आयोजनं भवति। अवसरेऽस्मिन् जून मासस्य 8 दिनाङ्कतः जून मासस्य 15 दिनाङ्कं यावत् काचित् अलौकिकी संस्कृतज्ञ स्वातंत्र्य वीर स्मृतिव्याख्यानमाला ऑनलाइन माध्यमेन परिसरेषु आदर्श महाविद्यालयेषु आदर्श शोध संस्थासु आयोज्यते। अस्माकं महाविद्यालये अपि प्रातः स्मरणीयानाम् अध्यक्षाणाम् आचार्य किशोरचंद्र पाढ़ी महोदयानां मार्गदर्शने प्राचार्य महोदयानां प्रियतमानां देवीपद रथ महोदयानां तत्त्वावधाने च स्मृतिव्याख्यानमाला महता वैभवेन आयोजिता भवति। अद्य तु पंचम दिवसः। अद्य जे अस्माकम् आधारपुरुषाः सन्ति तेषां परिचयस्य वस्तुतः आवश्यकता नास्ति। यतोहि श्रेष्ठम् अध्यापकं शिष्टं विशिष्टं शिष्यवत्सलं नित्यम् अध्यापनालिप्तं वनमालिं नमाम्यहम्। एते वनमाली विश्वाल महोदयाः अस्मदीयाः सन्ति, अस्माकं परिवारस्य सदस्याः सन्ति, अस्माकं मार्गदर्शकाः सन्ति, ज्येष्ठाः सन्ति, श्रेष्ठाः सन्ति, वरिष्ठाः सन्ति। अतः कार्यक्रमस्य प्रारम्भे वैदिक मंगलाचरणेन सभाजयति अनुजः दयानंद पाणिग्राही महोदयः। श्री गुरुभ्यो नमः। हरि ओम। नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो महद्भ्यो गुरुभ्यो नमः। ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनु बिर्व्यसेमहि देवहितं यदायुः। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। हरिः ओम। स्वस्तिर्भवतु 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 अयमारम्भस्य शुभाय भवतु। हरिः ओम। धन्यवादः। सम्प्रति आगतानाम् अतिथीनां स्वागतभाषणेन सभाजयन्ति अस्माकं प्रियतमः प्राचार्यः देवीपद रथ महोदयः। ओम गुरु ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरुरेव परम ब्रह्म तस्मै श्री गुरवे नमः। मुखं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपात्तमहं वन्दे परमानंद माधवम्। अद्य अस्माकं आनन्दस्य अवसरोऽयं यतो हि केन्द्रीय संस्कृत विश्वविद्यालयस्य आदेशानुसारम् अस्माकं महाविद्यालये सप्तदिवसीय स्मृति स्वातंत्र्य अमृतोत्सव उपलक्षे महोत्सव उपलक्षे संस्कृतज्ञ स्वातंत्र्य वीर स्मृति व्याख्यानमालायाः आयोजनं प्रचल्यते। अद्य तावत् अस्माकं चतुर्थ दिवसः। अस्मिन् अवसरे सर्वप्रथमं तावत् येषां निर्देशेन अस्य व्याख्यानमालायाः सर्वत्रैव प्रचल्यते तेषां केन्द्रीय संस्कृत विश्वविद्यालयस्य मान्यवराणां कुलपतीनां आचार्य श्रीनिवास वर्खेडी महोदयानां कृते महाविद्यालयस्य परिवारपक्षतः हार्दिकं कर्तव्यं विनिवेदयामि। अपि च
अस्या व्याख्यानमालायाः जे खलु निर्देशकः मन्यमन्यः आचार्यः रमाकान्त पाण्डे महाभागः तेभ्योऽपि आन्तरिकं कर्तव्यं व्यवहरामि। अद्य अस्माकं मध्ये आधार पुरुषत्वेन विराजिताः सन्ति केन्द्रीय संस्कृत विश्वविद्यालयस्य शैक्षणिक निर्देशकः तथा च वेदव्यास परिसरस्य निर्देशकचरः विभिन्नेषु शास्त्रेषु कृतभूरिभूमिः न केवलम् एकशास्त्रं व्याकरणशास्त्रे साहित्यशास्त्रे विभिन्नेषु शास्त्रे दर्शनशास्त्रे शास्त्रे विभिन्नेषु शास्त्रेषु जे खलु दक्षः अपि च जे खलु दक्ष प्रशासकः विविध ज्ञान विमण्डिताः मान्यवराः आचार्याः वनमाली विशाल महाभागाः एते महाभागाः तेषां बहुविधेषु कार्येषु निरताः सन्तोपि अस्माकम् आवेदनं स्वीकृत्य अस्माकं मध्ये सोऽभिस्ताः सन्ति। अतः एतेषां महाभागानां मुखारविन्दात् स्वातन्त्र्य संग्राम सम्बद्धानि संस्कृत काव्यानि इति विषये वयं शृण्मः। अतः एतेभ्यो आचार्येभ्यो महाविद्यालय परिवार पक्षतः मत्पक्षस्य च हार्दिकं अभिनन्दनं साधुवादं च व्याहरामि। अस्मिन्नेव अस्यां व्याख्यानमालायाम् अन्तर्जालमध्ये ये खलु आचार्याः छात्राः प्राध्यापकाः कर्म शिक्षाकर्मिणः समायोजन्ति तेभ्योऽपि मम मत्पक्षतः परिवारपक्षतः हार्दिकम् अभिवन्दनं साधुवादं विनिवेद्य अहं विरमामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। जयतु संस्कृतं, जयतु भारतम्। नमो नमः। धन्यवादः आचार्यः। आचार्यः भवन्तः उक्तवन्तः एते आधारपुरुषाः व्याकरणे शब्दशास्त्रे एतेषां प्रवेशः अपि तु दर्शने साहित्ये। अहं तु वक्तुमिच्छामि किञ्चित् तत्र अत्र प्रार्थयितुमिच्छामि। अत्र वयं सर्वे धन्याः यतोहि एते अस्माकं मार्गदर्शकाः सन्ति। अस्माकं एते सर्वदा अस्मान् प्रोत्साहनं प्रयच्छन्ति। यतोहि एते न केवलं व्याकरणशास्त्रे एतेषां प्रवेशः अपि तु साहित्ये वेदेषु दर्शने धर्मशास्त्रेषु एतेषां सुप्रवेशः वर्तते। तदेव कारणमस्ति सम्प्रति देशे विदेशे च प्रकाशितासु श्रेष्ठपत्रिकासु प्रायः 20,100 शोधलेखाः एतेषां प्रकाशिताः भवन्ति सन्ति। किञ्च 70 अधिकग्रन्थानां प्रकाशनम् एतेषां वैदुष्यं सूचयति। अतः अधिकं न तत्र वच्मि यतोहि वयं सर्वे अत्र एतेषां मुखारविन्दात् स्वातन्त्र्य संग्राम सम्बन्धानि संस्कृत काव्यानि कथम् आसन् तस्मिन् समये वयं सर्वे शृण्मः। अतः प्रार्थये कृपया आचार्यः स्वकीयैः आशीर्वचोभिः अस्मान् सनाथयन्तु इति आदरपुरुषः वनमाळि विश्वाल महोदयः। ध्वनि श्रूयते? श्रूयते श्रूयते। अस्तु। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। स्वातन्त्र्यामृत महोत्सवावसरे कालियाचक विक्रम ईश्वर आदर्श संस्कृत महाविद्यालयेन आयोजितायां संस्कृतज्ञ स्वातंत्र्यवीर स्मृति व्याख्यानमालायां पंचमसत्रे अणुप्रणाल्या समुपस्थितानां तत्र भवतां सर्वेषां विदुषां सहृदयानां च हार्दं स्वागतम् अभिनन्दनं च करोमि। परमादरणीयः
अस्माकं समेषां संरक्षकाः केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतयः प्रोफेसर श्रीनिवास बर्खिडी महोदयाः, अस्य महाविद्यालयस्य प्रबन्ध समितेरध्यक्षाः परमसुहृदः विद्वांसः प्रोफेसर किशोरचंद्र पाढ़ी महोदयाः, आदरणीयाः एव महाविद्यालयस्य सुयोग्याः प्राचार्याः डॉक्टर देवीपद रथ महोदयाः तथा संचालक महोदयाः जे अत्र सुष्ठु संचालयन्ति, मंगलाचरणकर्तारः डॉक्टर दयानंद नंद पाणिग्राही महोदयाः, अस्य महाविद्यालयस्य समेपि प्राध्यापकाः छात्राः तथा अन्ये च ये सर्वे विद्वांसः अत्र समुपस्थिताः सन्ति, तान् सर्वान् एकतन्त्रेण यथायोग्यम् अभिवाद्य स्ववक्तव्यं प्रस्तौमि। संचालकाः नृसिंह गुरुमहोदयाः अत्र कार्यक्रमम् इमं सम्यगेव सञ्चालयन्ति। मत्कृते प्रदत्तो विषयो वर्तते स्वातंत्र्य संग्राम संबद्धानि संस्कृत काव्यानि। अतः हम साक्षात् स्वव्याख्यानं प्रारब्धुमिहे। सर्वादौ शीर्षकानुसारं स्वातंत्र्य संग्राम संबद्धानां संस्कृत काव्यानां विषये किञ्चिदुक्त्वा अनन्तरं उदाहरणमुखेन चर्चां करिष्ये। यदा वयं स्वातंत्र्य संग्राम संबद्धानि संस्कृत काव्यानि इति वदामः, तदा स्वातंत्र्य वीरचरित परकाणि संस्कृत काव्यान्यपि तत्र अंतर्भवन्ति। एवं अत्र स्वातंत्र्य वीरचरित परकाणां संस्कृत काव्यानामपि चर्चा भविष्यति। एवमेव अहमत्र संपूर्ण व्याख्यानमालायाः शीर्षकम् अनुरुध्य संस्कृतज्ञ स्वातंत्र्य वीराणां विषयेपि आदौ किञ्चित् चर्चिष्ये। यतोहि तस्मिन् काले ये केऽपि संस्कृतज्ञाः आसन् ते येन केन प्रकारेण राष्ट्रस्य स्वतंत्रता संग्रामे संबद्धा आसन्। लेखमाध्यमेन, काव्यमाध्यमेन, पत्रपत्रिका माध्यमेन अथवा साक्षात् आंदोलन माध्यमेन तादृश संस्कृतज्ञ स्वातंत्र्य वीराणां संख्यापि महती वर्तते। अतः अत्र केवलं प्रमुखानां विषये चर्चां करिष्यामि। भारतीय स्वातंत्र्य संग्रामे यैः संस्कृतज्ञैः योगदानं कृतं तेषु पंडिता क्षमाराव महोदया अन्यतमा वर्तते। तया नैकानि काव्यानि कथासंग्रहाश्च प्रणीताः। कथापञ्चकमिति तस्याः कथासंग्रहः वर्तते। एवमेव तुकाराम चरितं, ज्ञानेश्वर चरितं, श्रीरामचरितम् इत्यादीनि बहूनि काव्यानि एतासां वर्तन्ते। किन्तु स्वातंत्र्य संग्राम संबद्धानि तस्याः काव्यचतुष्टयं प्रसिद्ध्यति। सत्याग्रह गीता, उत्तर सत्याग्रह गीता, उत्तर जय सत्याग्रह गीता तथा स्वराज्य विजयं च। एवमेव गंगा प्रसाद उपाध्यायेन आर्योदय काव्यं लिखितं तथा हरिप्रसाद द्विवेदिनः नाम अपि अस्मिन् प्रसंगे उल्लेखनीयं वर्तते। परन्तु एतत् प्रसंगे अप्पाशास्त्री राशिवडकरस्य नाम
सर्वोपरि उल्लेखनीय। यतो हि तस्य महोदयस्य भारतीय स्वातंत्र्य संग्रामे महद् योगदानं वर्तते। तेन सुनृतवादिनीत्याख्य संस्कृत पत्रिका माध्यमेन स्वातंत्र्य संग्रामाय काचन महत्वपूर्णा भूमिका परिकल्पिता। हरिदास सिद्धांत वागीशेनापि मेवाड़ प्रतापम् इत्याख्यं काव्यं लिखितवान्। तत्रैव बंगप्रदेशे श्री अरविंदो महोदयः भवानी भारतीम् इति काव्यं लिखितवान्, यत्र भारतमाता स्वपुत्रान् स्वतन्त्रतायै बोधयति प्रेरयति च। एवमेव एकोनविंश शताब्दे महान्तो संस्कृतज्ञाः विद्वांसः अभवन्, जे भारतीय स्वातंत्र्य संग्रामे प्रत्यक्ष रूपेण परोक्ष रूपेण वा योगदानं कृतवन्तः। यथा महर्षि दयानन्दः, भारतेन्दु हरिश्चन्द्रः तथा महावीर प्रसाद द्विवेदी। एते प्रसिद्धाः चिन्तकाः यद्यपि हिंदी कवयः अपि सन्ति, किन्तु एते संस्कृतज्ञाः, संस्कृत काव्यरचयितारः अपि वर्तन्ते। काकली इति काव्यस्य प्रणेता प्रसिद्धः संस्कृतकवि जानकीवल्लभ शास्त्री। एते महोदयाः 16 वर्षावस्थायाम् एव काकली इति संस्कृतकाव्यं लिखितवन्तः। वस्तुतः एतेपि हिंदी कवयः सन्ति, किन्तु संस्कृते एतेषां महती गतिर्वर्तते। बहूनि काव्यानि एतैः लिखितानि। भारतीय स्वातंत्र्य संग्राम पृष्ठभूमौ बंदी मंदिरम इति संस्कृते खंडकाव्यं श्री जानकीवल्लभ शास्त्री महोदयः लिखितवान्। वस्तुतः एतेषु संस्कृतज्ञेषु केचन साहित्यकाराः स्वयमेव भारतीय स्वातंत्र्य संग्रामे भागं गृहीतवन्तः, केचन कारावासमपि गतवन्तः। 1884 तमे वर्षे कांग्रेसस्य स्थापना अभवत्, किन्तु ततः पूर्वं तु समग्रे भारतवर्षे संस्कृतस्य आन्दोलनं बलवत्तरम् आसीत्। ईश्वरचन्द्र विद्यासागरस्य प्रयासेन संस्कृतज्ञाः एकत्रिताः अभवन्, येषां नेतृत्वं राजा राम मनोहर राय महोदयेन कृतम्। संस्कृते नैकानि चरितपरकाणि स्वातंत्र्य संग्राम संबद्धानि पद्यकाव्यानि लिखितानि। तेषु शिवाजी चरितपरकं महाकाव्यं श्री शिवराज्योदयं श्रीधर भास्कर वर्णेकरस्य, विवेकानंद चरितपरकं काव्यं विश्वभानु महाकाव्यं पी.के. नारायण पिल्लै वर्यस्य, श्री स्वामी विवेकानंद चरितं त्र्यंबक शर्मणः, दयानंद चरितपरकं काव्यं दयानंद दिग्विजयम् आचार्य मेधाव्रतस्य, अपरमपि दयानंद दिग्विजयम् अखिलानंद शर्मणः। एवमेव झांसीश्वरी चरितं सुबोधचंद्र पंत महोदयस्य, तत्र प्रयागात् प्रकाशितं। भगवत सिंह चरितं महाकाव्यं स्वयं प्रकाश शर्मणः, गुरु नानक देव चरितं विष्णुदत्त शर्मणः। एवमेव तिलक, नेहरू, इंदिरा गांधी, सुभाष बोसादीनां राष्ट्रनेतॄणां जीवनचरितान्यपि लिखितानि वर्तन्ते।
क्वचित् लेखरूपेण क्वचित् निबन्धरूपेण अथवा क्वचित् काव्यरूपेण तानि समक्षाम् आगतानि। तद्यथा इन्दिरागान्धीचरितं सत्यव्रतशास्त्रिणः, सुभाषचरितं श्री विश्वनाथ केशव छत्रिशास्त्रिणः, श्री शातवलेकर चरितं श्री विश्वनाथ केशव छत्रशास्त्रिणः, श्री जवाहर ज्योतिः महाकाव्यं रघुनाथ प्रसाद चतुर्वेदस्य, आत्माराम लाटकरस्य अनन्तचरितं यद् भारतीय शासकानां जीवनाधृतं काव्यमस्ति। ब्रिटिश सम्राजः अधिकृत्यापि जीवनचरितानि लिखितानि सन्ति बहूनि। तद्यथा जेपी पद्मनाभाचार्यस्य जार्जदेवचरितं, बागेवाडिकरस्य श्री गान्धीचरितं, श्री तिलकचरितं, पंढरीनाथाचार्यस्य लोकमान्य तिलकचरितं चेति। संपादक कुलगुरोः अप्पाशास्त्री राशिबुडकरस्य जीवनचरितं पंडित वासुदेवशास्त्रिणा 300 पृष्ठेषु 7 अध्यायेषु लिखितं। जवान् गान्धीचरितपरकानां संस्कृत पद्यकाव्यानां प्रश्नः तज्जीवनवृत्तम् अधिकृत्य शताधिकानि खण्डकाव्यानि तथा महाकाव्यानि लिखितानि वर्तन्ते। तेषु च केवलं महाकाव्यानि 30 अधिकानि सन्ति। गान्धीचरितपरक संस्कृत काव्यानां सूची गान्धी शान्ति प्रतिष्ठानेन प्रकाशिता वर्तते। तेषु केषाञ्चन काव्यानां नामानि इमानि सन्ति। गोविंद चंद्र मिश्रस्य संक्षिप्त श्रीमद् गांधी चरितामृतम्, बागेवाडिकरस्य श्री गान्धीचरितं, मथुरा प्रसाद दीक्षितस्य गांधी विजयम्, वृंदानंद शुक्लस्य श्री गान्धीचरितं, जयराम शास्त्रिणः श्री गांधी बान्धवम् इत्यादि। एवमेव स्वामिनः श्री भगवदाचार्यस्य श्री महात्मा गांधी चरितं महाकाव्यं, मधुकर शास्त्रिणः गांधीगाथा महाकाव्यं तथा बनमाली विश्वालस्य ममैव महात्मा महात्म्यम् इति महाकाव्यम्। एतस्य मे महाकाव्यस्य प्रस्तावनायां मया एतेषां काव्यानां सूचना अपि प्रदत्ता। गान्धिनः चरितं विश्वे बहुभिर्लिखितं नवम् अद्यापि लिख्यते नैकम् अग्रे लेखिष्यते पुनः। क्वचित् सत्याग्रही गीता गांधी गीतेति कथ्यते। गांधी चरित काव्यं च महाकाव्यं तथा लघु। भूयसी काव्य संख्यात्र पद्य काव्य प्रसंगतः 30 अधिक काव्यानि महाकाव्यानि केवलम्। गांधी संबद्ध काव्यानां पूर्णा सूची विनिर्मिता प्रकाशितास्ति। सा सूची गांधी शान्त्याख्य संस्थया परम विस्तार भित्त्यैव चोल्लिख्यन्तेऽत्र कानिचित् मथुरा प्रसादस्य श्री गांधी विजयो यथा। बागेवाडिकरेणापि श्रीगान्धी चरितं कृतं गोविंदचंद्र मिश्रेण श्रीगान्धी चरितामृतम्। वृंदावनेन शुक्लेन श्रीगान्धी चरितं नवम शास्त्रिणा जयरामेण श्रीगान्धी बान्धवं कृतम्। पंडिताख्या क्षमात्वत्र विशिष्योल्लेखमर्हति यस्य नैकानि काव्यानि गान्ध्याधृतानि सन्ति वै। स्वराज्य विजयाख्यं च काव्यं तस्य प्रसिद्ध्यति। हिंदुस्तान पाकिस्तान विभागो जत्र वर्णितः। सत्याग्रहाख्य गीतायाः भागत्रयं प्रसिद्ध्यति। काव्यत्रये कथा भिन्ना शीर्षकं भिद्यते पुनः। एका चुत्तरपूर्वास्ति गीता सत्याग्रहस्य वै। यथा मया उक्तम् उत्तर गीता सत्याग्रहः यथा एका चुत्तरपूर्वास्ति गीता सत्याग्रहस्य वै। उत्तर जयपूर्वान्या गीता सत्याग्रहान्विता। उत्तर जय सत्याग्रह गीता। ब्रह्मानंदेन शुक्लेन श्रीगांधी चरितं कृतं
देशस्वतन्त्रवार्ता च काव्येऽस्मिन् प्रतिपादिता। रमेशचन्द्रशुक्लेन रचितं गान्धिगौरवं प्रणीतं राष्ट्ररत्नं च यज्ञेश्वरेण शास्त्रिणा। महात्मविजयाख्यं च व्यासराजस्य शास्त्रिणः प्राणत्यागकथावृत्तं गान्धिनस्तत्र मार्मिकम्। जयेशेन कृता मोहनमञ्जरी स्वव्यक्तित्व महिम्ना च गान्धी मोहयितुं क्षमः। गान्धीगाथा प्रणीतास्ति मधुकैर्ण शास्त्रिणा। सम्पूर्णं गान्धीवृत्तं च सरसं तेन वर्णितम्। अन्यदस्ति महाकाव्यं चरितं च महात्मनः स्वामी भगवताचार्यः प्रणेता तस्य मन्यते। राष्ट्रसभापतिपूर्वं गौरवं शीर्षकेण वै। राष्ट्रसभापति गौरवम् एतत् काव्यनाम वर्तते। राष्ट्रसभापतिपूर्वं गौरवं शीर्षकेण वै लक्ष्मीनारायणेनापि काव्यं लिखितमुत्तमम्। भाषान्तरीय साहित्यं महात्मा परकं जगत् तेषु किञ्चित् विशिष्टं च संस्कृतेनुदितं पुनः। बाप्वाख्य काव्यं च बापु इति काव्यं वर्तते। बाप्वाख्यं आङ्ग्लकाव्यं च गद्ये नास्ति विनिर्मितम्, अनुदितं संस्कृतेन किशोरनाथ झा महोदयेन एतस्य गद्यकाव्यस्य संस्कृते अनुवादः कृतः। आङ्ग्लभाषाया काव्यं वर्तते बापू इति। ममापि गान्धीगाथा च मालायां सुमनं नवं सौन्दर्येण तथा योग्यं सौरभं प्रसरिष्यति। यथा मया उक्तं ममापि महाकाव्यं वर्तते महात्म्यम् इति। एतद्विषये वदामि। एतन्नवीनकाव्यं मे महाकाव्यकुटुम्बमतं जीवनवृत्तकाव्येषु स्थानं च लब्धुमर्हति। महात्मनश्च माहात्म्यं महोत्साहेन वर्णितम्। अतो महात्म्यं महाकाव्यं विशिष्यते। अनुप्रासश्चमत्कारः शीर्षके चानुभूयते। माहात्म्यं सचानुप्रास एवास्ति शब्दार्थो भयमिश्रितः। प्राचीना गान्धीगाथात्र भिन्नरीत्या प्रवर्तते। वचो वैचित्र्य भङ्ग्यापि काव्यं नवं च मन्यते। एवमेव नैकानि स्फुटकाव्यान्यपि वर्तन्ते। वाट्सप् मध्ये डॉक्टर सोमनाथ दासस्य स्फुटकाव्यं जातिधर्मनायकः मया पठितमासीत्। ममापि दाण्डीयात्रा तथा लवणसत्याग्रहाख्या मुक्तछन्दकविता पत्रपत्रिकासु प्रकाशिताः। एवं आधुनिक संस्कृत काव्यानाम् अवलोकनं कुर्मश्चेत् ज्ञास्यामः यत् गान्धिनम् अधिकृत्य लिखितानां ग्रन्थानां संख्या काव्यग्रन्थानां संख्या शताधिका वर्तते। पत्रपत्रिकासु प्रकाशितानां रचनानां गणनां कुर्मश्चेत् तत् संख्या असंख्या एव। पंडिता क्षमाराव महोदयायाः महात्मा गांधी जीवनचरितं 54 अध्यायेषु स्वराज्य विजयं यस्य नामोल्लेखः मया आदौ कृतम्। स्वराज्य विजय नाम्नि काव्ये यद् वर्णितं तद्विषये एकम् उदाहरणं प्रस्तूयते। महात्मा गांधी हिंदुस्तान पाकिस्तानयोः विभाजनेन महत् कष्टम् अनुभूतवान्। एतत् तथ्यं तत्र एवं वर्णितमस्ति। अयि भो बान्धवा मामा भैष्टास्मिन् प्रस्तुते मनाक् प्राणेभ्योऽपि हिमे प्रेयान् मातृभूमेः सुखोदयः। खण्डनं स्वशरीरस्य करिष्येऽहं सहस्रशः न तु स्वप्नेऽपि विच्छेदं चिन्तयिष्ये जनोर्भुवः।
तो जानि कव्यानि मया नामोल्लेख पूर्वकं चर्चितानि। तेभ्यः काव्येभ्यः किञ्चित् कानिचन उदाहरणानि इदानीं प्रस्तूयन्ते। ब्रह्मानंद शुक्लेन स्वकीये श्री गान्धीचरितं काव्ये गान्धिनः सत्य अहिंसा मार्गैः देशस्य स्वातन्त्र्यकथा वर्णिता अस्ति। तेनोक्तम् अहिंसया सत्यबलेन चैव कार्यान्यसाध्यान्यपि जानति सिद्धिम् इत्थं व्रतं यस्य सदा समृद्धं जयत्यसौ मोहनदास गान्धी। गान्धी गौरवम् इत्यस्मिन् काव्ये रमेशचंद्र शुक्लेन लिखितम् अंग्रेज शासकैः महात्मा गांधी अनेकधा कारावासे आबद्धा, महत्यो यातनाः तस्मै प्रदत्ताः, किन्तु सः स्वमार्गात् विचलितो नाभूत्। स च देशात् अंग्रेजान् दूरीकृत्य एव विश्रामं गृहीतवान्। मनीषिणं तं जगदेकबन्धुं कारालयस्थं विदधुः शीताङ्गाः। मुहुर्मुहुर्भारत भूविभूतिं साध्यात् परं नो विमुखो भवत्सः। जज्ञेश्वर शास्त्रिणा स्वकीये राष्ट्ररत्नम् इत्याख्ये काव्ये गान्धिनो वेशभूषान्वितं स्वरूपम् इत्थं वर्णितम्। कौपीनधारी कृशदेहबन्धो हस्ते समालं वितलम्बदण्डः आजानुखादी पटवेष्टितश्च सभारतश्च प्रतिभूतिरासीत्। अब तस्य राष्ट्रपितुः गान्धिनः वेशभूषा विषये वयं सर्वे परिचिता एव स्मः। केवल व्यासराजशास्त्रिणा महात्मविजयम् इत्यस्मिन् काव्ये लिखितं गान्धी स्वनश्वर शरीर त्याग समये धरित्रीमातरम् एवं प्रार्थयति, यदा कदाचित् मनुष्यरूपेण मम पुनः जन्म भविष्यति तर्हि भारतभूमौ एव मम जन्म भवेत् इति तेषाम् आकाङ्क्षा। त्वजम्ब भूयो मम जन्म भूयात् इतीव धात्रीं मुपगूहमानः श्रीराम रामेति गिरन् विशोकः शोकाम्बुधौ लोकमज्जयत्स। आराम इत्येवम् उक्त्वा ते प्राणान् त्यक्तवन्तः इति वयं जानीमः। जयशोपनाम्ना जयराम वेंकटेश पल्लेवारेण स्वकीये मोहनमञ्जर्याख्ये काव्ये कालिदासस्य शैलीम् अनुसृत्य लिखति अर्धाम्बरत्वेन निवेदितं वपुः। यथा तत्र कुमारसम्भवे वर्तते दिगम्बरत्वेन निवेदितं वसु, तथैव अत्र तां शैलीम् अनुसृत्य एते लिखन्ति अर्धाम्बरत्वेन निवेदितं वपुः सन्धार्य निष्काञ्चनलाक्षिकं ननु जातो जदा वर्तुलसन्निवेशकं मुमोह सभ्यान् कृतनाम मोहनः। मोहन चंद गांधी इति तस्य नाम वर्तते, भवन्तः जानन्त्येव। तस्य कथनम् एवमस्ति यत् गान्धिनो नाम्नि मोहन शब्दः योजितो वर्तते, अतः सः सर्वान् मोहयति, अथवा एवं कथयितुं शक्नुमः सः सर्वान् मोहयति, अथैव तत्र तन्नाम्नि मोहन शब्दः प्रयुक्तो अस्ति। मधुकर शास्त्रिणा गांधी गाथा इत्यस्मिन् काव्ये गान्धिनः जीवनी एवं वर्णिता। अनुबन्धा निकादेश गांधी न्यदधात् राज्य समख्यं
अनुबंधानिकादेश गांधी न्यदधात् राज्य समख्यम तत्स्वीकृतवान् आंदोलनम उद्घोषितवान् प्रत्यक्षम लवण नियम समतिक्रमणे स्या अभवन् निश्चयो गाढ़म दांडी यात्रा कृत मनुष्यैः 670 सार्धम। अब 76 लोगों के साथ ये दांडी यात्रा किए थे, इसका वर्णन है इसमें। श्री लक्ष्मी नारायण राष्ट्रसभापति गौरवम इत्यस्मिन् काव्ये लिखितं देशं स्वतन्त्रं कर्तुं गान्धिना सिद्धान्तत्रयं स्वीकृतमासीत्। खादी, संस्कृत भाषायाः महत्त्वं तथा विश्व शान्तेः उपस्थापन, सत्याहिंसा सत्वबोध त्रिवेण्याः चक्रं धृत्वा भारतेजा पताका स्वातन्त्र्यं जा स्वाश्रितेभ्यो दधाना सर्वोत्कृष्टा राजते भूतलेऽस्मिन्। एवं महान्ति काव्यानि सन्ति स्वातन्त्र्य संग्राम परकाणि। महान्तः संस्कृतज्ञाः कवयः प्रत्यक्षरूपेण परोक्षरूपेण भारतीय स्वातंत्र्य संग्रामे स्वकीयं योगदानं कृतवन्तः। एषा संपूर्ण व्याख्यानमाला तु स्वातंत्र्य वीर संग्राम संबद्धा वर्तते। महान्ति व्याख्यानानि अत्र पूर्वम् अभूवन्, इतः परमपि व्याख्यानानि सन्ति। सर्वे वक्तारः अमुं विषयम् अधिकृत्य स्वविचारान् प्रस्तोष्यन्ति। अतः बहु पुनः पृष्ठपेषणं न कर्तव्यं। संस्कृतज्ञानां कियत् योगदानम् आसीत् इति वयं सर्वे जानीमः एव। अतः इतः अधिकम् अनुक्त्वा अहं स्ववाचम् अत्रैव उपसंहरामि। आयोजकेभ्यः महाविद्यालयस्य प्राचार्य प्रमुखेभ्यः सर्वेभ्यः प्राध्यापकेभ्यः छात्रेभ्यश्च पुनः एकवारं धन्यवादान् साधुवादांश्च ज्ञापयित्वा विरमामि विस्तरात्। धन्यवादाः। धन्यवादाः आचार्याः। वयं धन्याः भवतां भाषणेन। वस्तुतः स्वातंत्र्य संग्राम संबंधानि संस्कृत काव्यानि इति विषयम् आधारीकृत्य अनालोचितानां विषयाणाम् आलोचनं भवद्भिः कृतम् इति अस्माकं सौभाग्यम्। अस्माकं छात्राणां महत् उपकाराय एव भवति। अस्माकमपि तत्र अध्यापकानामपि तत्र शोधप्रबन्धलिखने तत्र महत् उपकाराय भविष्यति इत्यत्र नास्ति संदेहस्य अवकाशः। वस्तुतः ममापि यद् महाकाव्यं वर्तते ततः उदाहरणानि अन्यस्मिन् प्रसङ्गे कदाचित् प्रदास्यामि। इदानीम् अन्येषां काव्येभ्यः एव उदाहरणानि मया प्रदत्तानि। अस्तु आचार्य, महान् सन्तोषः आचार्यः। सम्प्रति धन्यवादार्पणस्य अवकाशः अस्ति। प्राचार्यमहाशयः न सन्ति इति मन्ये। अस्तु, प्रकृतिम् अनुसरामः। वस्तुतः प्रियतमः छात्राः, भवन्तः सर्वे अपि धन्याः सन्ति। यतोहि अहं यदा छात्रः आसं, सत्यं वदामि, कदाचित् मम गुरुपादाः सत्यनारायण आचार्य महोदयः अपि च सुकान्तकुमार सेनापति महोदयः माम् एतेषां विषये सर्वदा वदन्ति स्म। यतोहि कदाचित् अहम् इलाहाबाद् प्रति गतवान्, तत्र रिफ्रेशर् कोर्स् आसीत्। अहं तस्मिन् समये तत्र शोधछात्रः आसम्। अतः सूर्यमणि रथमहोदयानां मम गुरवः सन्ति। तैः सह तथा च सत्यनारायण आचार्य महोदयैः सह मम गुरवः सन्ति। अहम् इलाहाबाद् प्रति गतवान् आसम्। तस्मिन् समये
एते अस्माकम् आधारपुरुषाः इलाहाबाद मध्ये आसन्। तस्मिन् समये बनमाली विश्वाल महोदयः के अर्थात बनमाली गुरवः के इति जिज्ञासा अस्माकम् आसीत्। यतोहि एतेषां काव्यं तस्मिन् समये वयं पठामः स्म। यतोहि अस्माकं गुरवः सर्वदा एतेषां विषये वदन्ति स्म। यदा यदा यत्र यत्र चर्चासत्रेषु अर्थात संगोष्ठिषु एते आगच्छन्ति तस्मिन् समये एभिः महाशयैः सह मिलनं महान् तत्र लाभदायकम् आसीत्। अतः भवन्तः सर्वे छात्राः धन्याः, यतोहि एतेषां दर्शनं भवन्तः साक्षात् एव कृतवन्तः। अतः प्रकृतिम् अनुसरामि। ये अस्माकम् आधारपुरुषाः सन्ति वस्तुतः ते प्राच्य पाश्चात्य आधुनिक साहित्यस्य एते संरक्षकाः सन्ति। वाग्देवतायाः प्रियपुत्रेण एते परिचिताः सन्ति। सुरभारती समुपासकाः सन्ति। संस्कृत शास्त्रे आधुनिक संस्कृत शास्त्रे साहित्य सम्प्रति एते उडुनाथ सदृशाः सन्ति। अतः एतेषां विषये केवलमात्रं वक्तुं शक्यते युक्त्या स्वशास्त्रं परिपाठयन्तं प्रीत्या रहस्यं सुविचारयन्तं सत्यानुरागं हृदये वहन्तं भक्त्या गुरुं तं मनसा स्मरामि, भक्त्या गुरुं तं मनसा स्मरामि।